केंद्रीय गृहमंत्री अमित शाह, भाजपाध्यक्षः जेपी नड्डा च द्विदिवसीयाम् असम यात्रायां स्तः। नेतृद्वयं नैकेषु कार्यक्रमेषु सहभागं करिष्यति। उभौ नेतारौ दलस्य राज्यस्तरीयायाः मुख्य समितेः उपवेशने अपि भागं भजिष्यतः। केंद्रीय औषधि मानक नियंत्रण संघटनेन प्रदत्ता सूचना। मैडन फार्मास्यूटिकल कफ सिरप इति पेयौषधस्य भारते नैव आपूर्तिः। प्रारूप परीक्षणाय पेयौषधं चंडीगढ़ं प्रेषितम्। विश्व स्वास्थ्य संघटनात् अभियाचितं विस्तृतं विवरणम्। गाम्बियायां कफ सिरप पेयौषधेन 66 बालानां मृत्यु संबद्धम् अस्ति प्रकरणम्। चेक गणराज्यस्य प्रागस्थले सम्मिलिताः यूरोपस्य 44 देशाः यूक्रेन रूसयोर्मध्ये प्रवर्तमानेन युद्धेन उत्पन्नाम् ऊर्जां संकटम् अवलम्ब्य चर्चां करिष्यन्ति। समेऽपि देशाः समानस्वरेण युद्धविरुद्धः विरोधः प्रदर्शितः। क्रीडावार्तासु दक्षिणाफ्रिका दलेन प्रथमे एव एकदिवसीये द्वन्द्वे भारतं 9 धावनाङ्कैः पराभूतम्। एतेन विजयेन समं श्रृंखलात्रयस्य स्पर्धायां दक्षिणाफ्रिकादलम् अग्रेसरम्। अपि च 36तमेषु राष्ट्रियखेलेषु क्रीडकानां भव्यं प्रदर्शनं प्रवर्तमानम्। अंकतालिकायां सर्विसेस् इत्येतस्य क्रीडकाः 41 स्वर्णपदकैः शीर्षस्थाने, हरियाणा द्वितीये अथ महाराष्ट्रं तृतीये स्थाने च। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। केंद्रीय गृहमंत्री अमित शाह अद्य पूर्वोत्तर राज्यस्य सिक्किमस्य यात्रारतः अस्ति। गृहमंत्री तत्र गैंगटोक नगरे डेरी कॉन्क्लेव इति दुग्धोत्पाद सम्मेलने सहभागं करिष्यति। स्वीय यात्रावधौ अमित शाह भारतीय जनता पार्टी इति दलस्य मुख्य समित्योपवेशने सम्मिलितः भविष्यति। श्री अमित शाह सरदार वल्लभभाई पटेल वर्यस्य प्रतिमायाः अनावरणम् अपि करिष्यति। सममेव केंद्रीय गृहमन्त्रिणः अमित शाहस्य तत्र सिक्किम मुख्यमन्त्रिणा प्रेम सिंह तमांग इत्यनेन समं मेलनस्य अपि कार्यक्रमः अस्ति। भारतीयेन समवायद्वारा गाम्बिया देशाय निर्यात बालायाः कफ सिरप इति कासपेयौषधस्य विरोधे विश्व स्वास्थ्य संघटनेन प्रतिदेवना प्रकटिता। प्रकरणस्य आरंभिके अन्वेषणावधौ ज्ञातं यत् मेडन फार्मास्यूटिकल्स लिमिटेड समवायाय एतत् विकसना अनुमतिः केवलं निर्याताय प्रदत्ता अस्ति। समवायेन केवलं गाम्बिया देशाय एतस्य सिरपौषधस्य निर्यातः कृतः अस्ति। अथ भारते पेयौषधम् एतत् नैव विक्रीतम् अस्ति। अत्रान्तरे औषधम् एतत् चंडीगढ़ स्थितायां प्रयोगशालायां परीक्षणाय प्रेषितम् अस्ति। परीक्षणानन्तरं प्राप्तेन स्पष्टता आधारेण अग्रिमं कार्याचरणं विधास्यते। अमेरिका भारत सामरिक स्वच्छोर्जा सहभागितायाः USIS-CEP इत्येतस्याः मन्त्रिस्तरीया वार्ता अमेरिकायाः वाशिंगटन नगरे प्रचल्यमाना अस्ति। पेट्रोलियम प्राकृतिक गैस मंत्री हरदीप सिंह पुरी अथ अमेरिकायाः ऊर्जा सचिवः जेनिफर ग्रानहोम एतस्याः वार्तायाः सहाध्यक्षतां करोति। अत्रान्तरे हरदीप पुरी अमेरिकायाः ऊर्जा समवायानां मुख्य कार्यपालक अधिकारिभिः समम् अपि चर्चां करिष्यति। अवधेयं यत् अमेरिका भारत सामरिक स्वच्छोर्जा सहभागिता अमेरिका भारत जलवायु स्वच्छोर्जा 30-2000 वर्षस्य सहभागितायाः अंतर्गतं प्रारब्धा आसीत्। गतवर्षे अप्रैल मासे आयोजिते जलवायु शिखर सम्मेलने प्रधानमंत्री नरेंद्र मोदी अथ अमेरिकायाः राष्ट्रपति जो बाइडेन उक्त सहभागिता विषये घोषणां कृतवन्तौ। ध्येयं यत् हरदीप पुरी अक्टोबर 11 दिनाङ्कं यावत् अमेरिकायाः वाशिंगटन DC स्थले अथ ह्यूस्टन नगरे आधिकारिक व्यावसायिक प्रतिनिधिमण्डलस्य नेतृत्वं करोति। केंद्रीय पेट्रोलियम प्राकृतिक गैस मंत्री हरदीप सिंह पुरी यात्रायै अमेरिकां गतः अस्ति। असौ वाशिंगटन DC स्थले विश्व बैंकस्य इंटरनेशनल फाइनेंस कॉर्पोरेशन इत्यस्य नेतृत्वेन समं मन्त्रणां कृतवान्। अवधेयं यत् हरदीप सिंह पुरी वाशिंगटन DC स्थले US इंडिया स्ट्रेटेजिक क्लीन एनर्जी पार्टनरशिप
इति अमेरिका भारत रणनैतिक स्वच्छोर्जा सहभागितायाः मन्त्रिस्तरीय संवाद कार्यक्रमे भारतपक्षतः सहाध्यक्षतां करोति। विदेशमन्त्री डॉक्टर एस जयशंकरः स्वयात्रायाः द्वितीय चरणे ऑस्ट्रेलिया देशस्य कैनबेरा नगरं सिडनी नगरं च सम्प्राप्स्यति। ध्येयम् इदं यत् विदेशमन्त्रिणः अस्य वर्षस्य ऑस्ट्रेलियायाः एषा द्वितीया यात्रा अस्ति। अत्र डॉक्टर एस जयशंकरः ऑस्ट्रेलियायाः विदेशमन्त्री पदासीनया पेनिंग वांग इत्येतया सह विदेशमन्त्रिणां 13तमे उपवेशने सहभागं करिष्यति। असौ ऑस्ट्रेलियायाः उपप्रधानमन्त्रिणा रक्षामन्त्रिणा च रिचर्ड मार्लेस इत्येतेन सह मेलनम् अपि करिष्यति। विदेशमन्त्री डॉक्टर एस जयशंकरः न्यूजीलैंडस्य प्रधानमन्त्री जेसिंडा आर्डेन इत्यमुं मेलितवान्। ट्वीट सन्देशे डॉक्टर जयशंकरः उक्तवान् यत् मेलनावधौ परस्पर सहयोगं सुदृढयितुं संवादः समाचरितः। नेतृद्वयेन व्यापारिक सामञ्जस्यम् अथ देशयोः मध्ये सम्पर्कं समेधितुं सहमतिं प्रकटितवत्। विदेशमन्त्री डॉक्टर एस जयशंकरः स्वीये न्यूजीलैंड यात्राकाले मोदी एट 20 ड्रीम्स मीट डिलीवरी इत्यस्य पुस्तकस्य विमोचनम् अपि कृतवान्। सममेव विदेशमन्त्री ऐषमः कीवी इंडियन हॉल ऑफ फेम अवार्ड्स पुरस्कारम् अपि प्रदत्तवान्। कार्यक्रमे न्यूजीलैंडस्य प्रधानमन्त्री जेसिंडा आर्डेन अपि उपस्थिता आसीत्। अत्रावसरे विदेशमन्त्री उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः 20-कालात्मकः कार्यकालः सर्वान् प्रेरितवान्। विदेशमन्त्री डॉक्टर जयशंकरः कथितवान् यत् उपनिवेशवादस्य अनन्तरम् अधिकनिष्पक्षम् अथ समानाधारित व्यवस्थायाः नियमने भारत न्यूजीलैंडयोः विशिष्टा भूमिका अस्ति। ऑकलैंड नगरे न्यूजीलैंड देशस्य विदेशमन्त्रिणां समं संयुक्त संवाददातृसम्मेलने डॉक्टर जयशंकरः कथितवान् यत् देशाभ्यां व्यापार, शिक्षा, प्रौद्योगिकी, कृषिव्यापारादि विषयेषु सम्पर्कसमेधनाय ध्यानं प्रदातव्यम्। India and New Zealand together, we shape the larger region, the Indo-Pacific region. There was a discussion on some current, some pressing issues like the situation, the security situation in the Indo-Pacific, the consequences of the Ukraine conflict. And naturally, we spent some time on the major global issues, most of all climate action, climate justice. Some of the initiatives which India has been sponsoring over the last few years, the International Solar Alliance, the Coalition for the Disaster Resilient Infrastructure, the initiative for the resilient island states. विदेशमन्त्री कोविड उपायद्वारा प्रभावितानां भारतीय विद्यार्थिनां प्रकरणे अपि चर्चां कृतवान्। अथ न्यूजीलैंडे पठनार्थम् इच्छुकेभ्यः विद्यार्थिभ्यः विदेशगमनानुमति पत्र प्रदान प्रक्रियां द्रुतं कर्तुम् आग्रहं कृतवान्। We spoke a bit about the need for better air connectivity. I also raised with the minister concerns which some of our students have faced. परिषद स्वीयं 25 वर्षपूर्ति अवसरम् उपलक्ष्य कार्यक्रमम् आयोजितवती। कार्यक्रमस्य आदर्शवाक्यं गुणवत्तायाः आत्मनिर्भरता इति आसीत्। आदर्शवाक्यमिदं भारतीय गुणवत्ता परिषद द्वारा विहितानां सेवानाम्, उत्पादानाम् अथ जीवने गुणवत्ता प्रदान पराणां प्रयासानां स्मरणं कारयति। कार्यक्रमे उद्घाटन सत्रस्य अध्यक्षतां केन्द्रीय मन्त्री पीयूष गोयलः विहितवान्। तेन परिषदः प्रयासाः प्रशंसिताः। पीयूष गोयलः उक्तवान् यत् गुणवत्ता एकं राष्ट्रियाभियानम् अस्ति, यद्य भारतं परिभाषयति, न तु वस्तुमात्रम्। All these various organizations working in tandem, working towards a world-class quality system which can help us scale up absorption of quality standards, which can help take the national quality mission to every citizen and every business, so that the business environment, the investment environment that we have been able to create can grow from strength to strength and can help India achieve our mission of becoming a developed nation
by 2047. विश्वस्य सर्वाधिक प्रतिष्ठित नोबेल पुरस्काराणां घोषणा सततं प्रवर्तमाना अस्ति। गुरुवासरे साहित्याय नोबेल पुरस्कारस्य घोषणा अभवत्। फ्रांस देशीयायाः लेखिकायाः एनी एरेनॉक्स इत्येतस्याः नामोद्घोषणा साहित्यस्य नोबेल पुरस्काराय अभवत्। रॉयल स्वीडिश अकेडमी ऑफ साइंसेज इत्येतया अकादम्या 20-द्वाविंशतिसहस्रतमाय वर्षाय साहित्यक्षेत्रस्य नोबेल पुरस्कारस्य घोषणा लेखिकायै एनी एरेनॉक्स इत्येतस्यै कृता। तस्मै व्यक्तिगतस्मृतेः प्रारम्भिकावस्थाः व्यवस्थाः सामूहिक प्रतिबन्धान् च सम्मुखम् आनेतुम् एषः पुरस्कारः प्रदत्तः। एरेनॉक्स इत्येषा लेखनम् एकं राजनैतिक क्रियाकलापं मन्यते येन सामाजिक समानतायाः सन्दर्भे विश्वे जागृतिः भवेत्। यूक्रेन रूसयोर्मध्ये प्रवर्तमानेन युद्धेन उत्पन्नम् ऊर्जा संकटम् अवलम्ब्य चर्चार्थं बृहस्पतिवासरे चेक गणराज्यस्य प्रागस्थले यूरोपस्य 44 देशाः सम्मिलिताः अभवन्। समेऽपि देशाः समानस्वरेण यूक्रेनम् आलक्ष्य प्रवर्तमानस्य युद्धस्य विरोधे प्रदर्शनं कृतवन्तः, एकतायाश्च सन्देशं प्रदत्तवन्तः। एतस्मिन् सम्मेलने यूरोपीय संघस्य 27 सदस्यदेशैः समं बल्कानस्य अथ पूर्वीय यूरोपस्य देशाः ब्रिटेन तुर्की च सम्मिलिताः अभवन्। अत्रान्तरे यूरोपीय देशानां नेतारः ऊर्जा संकटं समेत्य अनेकेषां प्रकरणानां समाधानाय चर्चां कृतवन्तः। गुजराते प्रवर्तमानासु 38तमासु राष्ट्रीय क्रीडासु क्रीडकानां भव्यं प्रदर्शनं द्रष्टुं शक्यते। गुरुवासरे क्रीडिते द्वन्द्वे आकर्षि कश्यपः बैडमिंटन क्रीडायाः एकल प्रतियोगितां विजितवती। तत्रैव पुरुषवर्गस्य प्रतियोगितां साई प्रणीतः विजितवान्। तरणस्पर्धायाम् एकं वारं पुनः माना पटेलस्य भव्यं प्रदर्शनं दृष्टिं गतम्। अंकतालिकायां सर्विसेस् इत्येतस्य क्रीडकाः 96 पदकैः सह शीर्षस्थाने सन्ति। एतेषु पदकेषु 41 स्वर्णपदकानि सन्ति। अंकतालिकायां द्वितीयस्थाने हरियाणा अस्ति, यस्य क्रीडकाः साम्प्रतं यावत् 29 स्वर्णपदकानि प्राप्तवन्तः। 24 स्वर्णपदकैः सह महाराष्ट्रम् अंकतालिकायां तृतीये स्थाने अस्ति। भारत दक्षिणाफ्रिकयोः मध्ये 3 एकदिवसीय क्रिकेट स्पर्धानां शृंखलायाः प्रथमा स्पर्धा ह्यः लखनऊ स्थिते इकाना क्रीडाङ्गणे अभवत्। दक्षिणाफ्रिका दलेन पूर्वं क्रीडता भारतीय दलस्य समक्षं 50,200 धावनाङ्कानां लक्ष्यं स्थापितं, यस्य प्रत्युत्तरे भारतीय दलं निर्धारित 40 क्षेपचक्रेषु 8 क्रीडकानां हानिः पुरस्सरं 40,200 धावनाङ्कान् एव अधिगतवत्। भारतीय पक्षतः संजू सैमसनः 86 धावनाङ्काः अर्जितवान्। पुनरपि दलेन विजयः नैव प्राप्तः। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।